परमेश्वरो भिन्नत्वेन उपपादितस्य। ततश्च विषयवाक्ये मृत्युशब्दो अवान्तर संहाराधिकारित्वा विशेषान् मृत्यु मृत्यु यमचित्रगुप्तादीनामिव संहार रुद्रस्यापि उपलक्षक उपलक्षक इति श्रुत्यन्तरानुसारेण विषयवाक्यतोऽपि तत्सिद्धिः इति भाष्याभिप्रायः। एवं हिरण्यगर्भाधिकरण शारीराधिकरणाभ्याम् अनेन अधिकरणेन च त्रिमूर्त्युत्तीर्ण उत्तीर्णत्वेन सिद्धे स्वरे परमशिवे सर्वेषां वेदान्तानामिह समन्वयः प्रतिपाद्य इति सिद्धम्। यत्तु पुराणेषु क्वचित् क्वचित् हिरण्यगर्भस्य नारायणस्य संहाररुद्रस्य वा त्रिमूर्त्युत्तीर्णत्ववचनं तत्सर्वं तत्तद्विभूति भूताधिकारिपुरुषापेक्षम्। सन्ति खलु त्रिमूर्तीनाम् अधिकारी पुरुषाः तत्र अवान्तरसृष्टिस्थितिसंहारकारिणः। यथा हिरण्यगर्भस्य विराटकालपुरुषाः नारायणस्य अनिरुद्धप्रद्युम्नसङ्कर्षणाः संहाररुद्रस्य भवमृडहराः एते च वायुसंहितायां निरूपिताः। न च ब्रह्मविष्णुरुद्राणां प्रत्येकं त्रिमूर्तिरूपाधिकारी पुरुषवत्व अभ्युपगमे शिवस्य त्रिमूर्त्युत्तीर्णत्ववचनानां भवमृड हरातीत संहार रुद्र विषयत्व संभवेन प्रधान त्रिमूर्त्युत्तीर्ण परमशिवा सिद्धि प्रसंगः। वायुसंहितायामेव सृजत्यशेषमीशस्य शासनात् चतुराननः तिसृभिर्मूर्तिभिश्चापि पाति चान्ते निहन्ति च। विष्णु पालयते विष्णुं विश्वयोनिर्नियोगतः सृजते ग्रसते चापि स्वकाभिस्तनुभिस्त्रिभिः। हरत्येतज्जगत्सर्वं हरः तस्यैव शासनात् सृजत्येतच्च विश्वात्मा त्रिधा भिन्नस्तु रक्षति इति स्वस्वव्यूहभूतमूर्तित्रयातीतप्रधानमूर्तित्रयपरत्वेन परमशिवस्य निरूपणात्। अतः नात्र कश्चित् विरोधः इति समंजसम्। त्रिदेवानां हिरण्यगर्भस्य विराट काल पुरुषश्च त्रिमूर्तयः सन्ति। नारायणस्य अनिरुद्ध प्रद्युम्न संकर्षणः, संहाररुद्रस्य भवमृडहराः इति वायुसंहितायां निरूपिता। संहाररुद्रस्य भवमृडहरा इत्येव येषामेव संहारकत्वं स्यात्। परमेश्वरस्य और सर्वसंहारकर्तृत्वम् इति कल्पना तत्र तत् किमर्थं स्यात्? तस्य समाधानं क्रियते यत् स्वस्वव्यूहभूत मूर्तित्रयातीत प्रधानमूर्ति मूर्तित्रयपरत्वेन एकैकस्य न ब्रह्मा नारायण विष्णुः रुद्र एतेषां मूर्तित्रयेषु एकैका मूर्तिः प्रधाना वर्तते। तो एवं प्रधानासु त्रिमूर्तिभ्यः परत्वेन परमशिवः निरूप्यते वायुसंहितायाम्। अत एव नात्र कश्चित् विरोधः इति सर्वं समञ्जसं। तो एतावता अधात्र अधिकरणं समाप्तम्। अत्ताचराचरग्रहणात् इत्यस्य अर्थः अपि भगवत्पादमतेऽपि कठवल्यामपि एकसदृशं मयो वर्तते, किन्तु श्रीकण्ठाचार्यमतेऽपि एक एव। प्रायशः भगवतः भाष्यकारमतम् एव अत्र आसादितं। महान्तं विमात्मानं प्रकरणात् ये रामानुजमते गुहां प्रविष्टावात्मानौ हि तददर्शनात् विशेषणाच्च चतुस्सूत्रात् मतमिदम् अधिकरणम्। अत्र अस्मिन् अधिकरणे अधिकरणे सूत्राणां संख्या किञ्चित् भिद्यते इति विशेषः। विषयवाक्यं समानमेव। पूर्वस्य अन्तिमसूत्रे परमात्मा न भोक्ता इति उक्तम्। तर्हि सर्वत्र भोक्तृतया प्रतीयमानो जीव एव स्यादित्याशङ्क्याः
अत्ता चराचर ग्रहणात् अत्र अत्ता जीवो न परमात्मा वा जीवो वा परमात्मा वा इति संशयः। कर्मनिमित्तस्य भोक्तृत्वस्य परमानंद संभवात् जीव एव अत्ता इति पूर्वपक्षः। तत्र कृष्णचराचर अत्र परमात्मन्येव संभवात् लयश्च कृष्णचराचरत्वस्य कृष्णचराचरत्वस्य अत्ता चराचर ग्रहणात् चरस्य अचरस्य च ग्रहणात् यत् यत् अतृत्वं भोक्तृत्वं यद् भवति तत् केवलं परमात्मनः एव संभवति, जीवस्य नहीं। जीवस्य किम् अणुत्व संसारित्व कर्तृत्व भोक्तृत्व दुःखित्वादि लक्षणात् कर्मनिमित्तस्य भोक्तृत्वस्य परमानंद संभवात् जीव एव अत्ता इति पूर्वपक्षः। इत्यपि तत्र एकसदृशमेव अस्याः श्रीकण्ठमतवद् एव अर्थः श्रीकण्ठमत एव प्रकरणाच्च इत्यस्य अर्थः समानमेव। इदानीं गुहाधिकरणं प्रवृत्तम्। अथ गुहाधिकरणम् इहाधिकरणे सर्वसंहर्तृत्वलक्षणेन सिद्धस्य परमेश्वरस्य द्वासुपर्णा अग्र एवं अवधार्यं यत् श्रीकण्ठाचार्येण श्वेताश्वतर श्रुतिरेव अत्र प्रमाणत्वेन उदाहृता। भगवता भाष्यकारेण काठकश्रुतिः उदाह्रियते। अन्यत्र ये मध्वादिभ्यः तेभ्यः ऋग्वेदीय मंत्रः उदाह्रियते। इत्यादिना प्रसिद्धं स्वविभूति जीव साहचर्यम् अभिव्यञ्जयितुम् अधिकरणान्तरारम्भः। सर्वसंगर्तृत्वलक्षणेन सिद्धस्य परमेश्वरस्य द्वासुपर्णा इत्यादिना प्रसिद्धस्य स्वविभूति जीव साहचर्यम् अभिव्यञ्जयितुम् येषां मते येषां दर्शने उभयोः जीवेश्वरयोः नित्यभेदः स्वीक्रियते तेषां परितोषाय अग्रिमं ये वर्तते द्वासुपर्णा सयुजा सखायौ समाने वृक्षे परिशस्व जाते किं द्वासुपर्णा सयुजा सखाय समाने अयोरन्यः पिप्पलं स्वादवत्ति अनश्नन्नन्योऽभिचाकशीति इत्यादिना प्रसिद्धं स्वविभूति जीव साहचर्यम् अभिव्यञ्जयितुम् अधिकरणान्तरारम्भः। गुहां प्रविष्टौ आत्मानौ हि तद्दर्शनात्। उभयोः गुहां प्रविष्टौ आत्मानौ तद्दर्शनात्। दर्शनात् अत्र मन्ये तद्दर्शनात् इति वेदहृदं पिबन्तो सुगतस्य लोके गुहां प्रविष्टो परमे परार्धे छाया तपो ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च तृणाचिकेताः इति श्रूयते अस्य विषयः। गुहां प्रविष्टौ परमे परार्थे तत्र गुहां प्रविष्टौ आत्मानौ हि तद्दर्शनात्। गुहादिकरणे गुहायाम् उभौ जीवेशयोः गुहायामेव स्थितिः वर्तते। पुरा तु उभयोः नारायण हृदय गुहा अर्भकौकत्वात् इत्यधिकरणे श्रीकण्ठाचार्यः जीवस्य उपासकः नारायणः खलु तस्यैव हृदये सर्वं सन्निविष्टं तस्मिन् सर्वं प्रतिष्ठितं। जीवस्य स्वमुष्टिपरिमिते आकाशे स्वमुष्टिपरिमिते हृदये तस्मिन् अवच्छिन्ने आकाशे सर्वं समावेशितुं न शक्यते, सर्वं न भवति इति उपरि अस्माभिर्कौकत्वात् इति सूत्रे अस्माभिरधीतम्। अत्र गुहां प्रविष्टो उभयोः उपासक नारायणस्य उपास्य शिवस्य परमेश्वरस्य उभयोः एव हृदयगुहायां निहितत्वम् अस्मिन् सूत्रे वर्तते। यः सुकृतस्थाने परार्धे ब्राह्मणादिशरीरे हृदयगुहां प्रविष्टौ फलभोक्तारौ छायातपौ यदा छायातप इत्यादीनाम् अन्योन्यविनाभावः भवति एवमेव ब्रह्मविदो वदन्ति पञ्चाग्नयो ये पञ्चाग्नयः अर्थात् ये पञ्चाग्नि उपासकाः और ये तृणाचिकेत इति उपासक कश्चित् ये विभ्रमा अपि जायेत ये तृणाचिकेतः ये अग्नयः तृणाचिकेत अग्निः यमः नचिकेतसे उपदिशति। तो इससे पूर्वमेव तस्य तृणाचिकेत इति नाम कथं कृतं तद्वयम् अग्रे विचारयिष्यामः। इह तु सुकृतस्थाने परार्धे ब्राह्मणादिशरीरे हृदयगुहां प्रविष्टो
फलभोक्तारौ छायातपौ विलक्षणौ कौचित् औकौचित् औकः औकौचित् श्रूयेते तावैतो बुद्धिजीवो परमेश्वरो जीव परमेश्वरो वा इति संदेहः। संगतिं सूचयन् उत्तराधिकरणम् अवतारयति। पठ्यताम्। अच्छा, क्वचित् फलयितः। पूर्वाधिकरणे संहार रुद्र संभावित सर्वसंहर्तृत्वेन त्रिमूर्ति उत्तीर्णः परमेश्वरः प्रसादितः। तत्प्रसाधनोपयोगी भाष्यलिखितार्थ अथर्वशिखादि श्रुतिसद्भाव सूचनेन अथर्वशिखादि उक्त प्रकारेण मुमुक्षुभिः स एव ब्रह्म विष्णु रुद्रादि सकल इतर परित्यागेन उपासनया साक्षात्करणीय इति सूचितम्। तद अनुपपन्नो अथर्वशिखादि शिखादिषु अथर्वशिखादिषु उन्मनान्त सकल भुवनातीत सोमलोकवर्तित्वेन श्रुतस्य हरिश्चाहं च रुद्रश्च तथा नीच सुरासुरा तपोभिः उग्रैरद्यापि तस्य दर्शनकाङ्क्षिणा इत्यादिषु चतुर्मुखादिवचनेषु मूर्त्यात्मभिः अपि दुर्दर्शत्वेन प्रसिद्धस्य तस्या अस्मदादिभिरुपासनया साक्षात् कर्तुम् अशक्यत्वात् इत्याशंका निवारणाय तस्य सदोपासक सहचारित्वेन नित्यसौलभ्यं व्यञ्जयितुम् अधिकरणान्तरारम्भ इति आपेक्षिकी संगति। अस्य संगति पूर्वं तु तत्र प्रोक्तं तत् जीवेश्वरो वा गुहां प्रविष्टौ आत्मानौ तद्दर्शनात् ये गुहां प्रविष्टौ परमे परार्धौ ऋतं पिबन्तौ सुकृतस्य लोके यत् ये द्वयोः तत् बुद्धिजीवौ जीवपरमेश्वरो वा इति कस्य अत्र अभिप्रायः तात्पर्यं भवति इत्यस्य मीमांसार्थं द्वितीयम् अधिकरणम् आरभ्यते। अधिकरणारम्भस्य द्वितीयः हेतुः। अत्र अथर्वशिखोपनिषदि तु चतुर्मुखादिवचनेषु तत्र एभ्यः अपि अधिकत्वेन यतो हि सर्वेपि अस्य नित्यं दर्शनकाङ्क्षिणः इति उक्त्या हरिः अहं रुद्रः अन्ये च सुरासुराः तपोभिरुग्रैरद्यापि तस्य दर्शनकाङ्क्षिणः इति चतुर्मुखः मूर्त्यात्मभिः अपि दुर्दर्शत्वेन मूर्त्यात्मभिः त्रिमूर्तीनाम् अपि दुर्दर्शत्वेन यत्र ये प्रपंचसारः बहुतादीतं बॉबी भट्टजी जी स्वामी चरण। तो प्रपंचसारे यः सर्वेश्वरः त्रिदेवानां बोधगम्यः भवति न वा? जी जी भवति नहीं बहुत ही सुंदर। न भवति। इदानीं स्वयं स्वात्मानं तत्र मूर्तं रूपं धृत्वा एतान् येषां प्रश्नान् येषाम् एतान् किं समादधाति येषां शङ्कां समादधाति तदानीमेव भवति। तत्र किम् उक्तं यमेव ईश्वर वृणुते तनुं स्वाम्। स्वतस्तु त्रिदेवेभ्यः ध्यानादिभिः साक्षात् कर्तुं न शक्यते। क्षीरसागर तत्र क्षीरसागरः भवति अतीव शुद्धान्तःकरणं त्रिदेवानां शुद्धान्तःकरणवताम् एव बोधगम्यः विषयः। तो तत्र प्रश्नानि पृच्छन्ते शङ्कायाः समाधानं यद्भवता क्रियते तत्तु केवलं तादृशं रूपम् आसाद्य एव क्रियते। अत एव प्रोक्तं तपोभिरुग्रैः अद्यापि तस्य दर्शनकाङ्क्षिणः। अद्यावधिः त्रिदेवाः तं साक्षात्कारः नाम प्रत्यक्षीकर्तुम् अक्षलक्षीकर्तुं न शक्नुवन्ति। केवलं समाहितान्तःकरणेन अवहितकरणेन्द्रियसञ्चारवद्भिः एभ्यः स्वात्माभेदेन अभ्युपगन्तुं शक्यते, न तु इदङ्कारास्पदत्वेन, न तु प्रमेयकूटौ प्रविष्टस्य परमेश्वरस्य प्रमेयत्वेन अभ्युपगमः शक्यते एभ्यः। ननु यथा महाप्रभुः परमेश्वरः केन हेतुना अस्मदादीनां साक्षात्कार सौकर्याय
साहचर्यम् अनुमोदेत इत्याकांक्षाया। ये साक्षात्कारः साहचर्यं तद्भवति अतीव मन्दानां। यदा श्रीमद्भागवते वर्तते एकस्तु भगवतः स्वरूपं यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै। ये रामचंद्र शर्मा महाभागा संप्राप्ता। आचार्य चरण कमलेभ्यो नमो अस्मि आचार्य। अच्छा, यो वै वेदांश प्रहिणोति तस्मै तम्हदेवमात्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये। तत्र अंतःकरण असंभिन्न बोधत्वेन परमेश्वर भगवतः निरूपणं कृतम्। आत्मबुद्धिप्रकाशम् तो तत् बुद्ध्यादीनां प्रकाशकत्वात् तत् बुद्ध्यादिभ्यः तस्य अभ्युपगमः न शक्यते। सत्यम्। द्वितीयः श्रीमद्भागवते वर्तते यत्र ये भगवतः ये चतुश्लोकी भागवतस्य अवतरणिकायां तत्र भगवान् चतुर्मुख ब्रह्माणं करेण स्पृष्ट्वा एकया अन्यत्र नयति। भगवान् श्रीहरिः ब्रह्माणं चतुर्मुखं हिरण्यगर्भं करग्राहिकया अन्यत्र नयति। तत्र स्वात्मानं ज्ञापयति परिचाययति किम् अहमेवासमेवाग्रे नान्यत सतसतः परं। किं वर्तते पश्चादहं यदेतच्च यो शिष्येत सोऽस्म्यहम्। हृदयर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासः यथा तमः। तो एवं तत् श्रीमद्भागवतस्य उपाख्यानं मन्दमध्यानां बुद्ध्यादौ तत्त्वस्य अवताराय वर्तते। तत्र वस्तुतः भगवान् शङ्खचक्रगदाधारी चतुर्मुखं ब्रह्माणं करावलम्बेन क्वचित् अन्यत्र रहसि नीत्वा तस्य कर्णयोः एवम् आमन्त्रयति इति तद्वस्तुतः नैव अभूत्। किन्तु यतो हि लौकिकाः एतावान् मात्रम् अधिगन्तुं ये समर्थाः तेभ्यः ये अन्तःकरण असम्भिन्नबोधः भवति। परमात्मा प्रत्यगात्मा अन्तःकरणवृत्तीनां प्रकाशकः तेन प्रकाशिताः अन्तःकरण और कर्णेन्द्रियाणि स्वस्वव्यापारे प्रवर्तन्ते इति सर्वेषां बोधगम्य विषयः नास्ति। अत एव मन्दमध्यानाम् उपकाराय तत् रूपकं वर्तते। एवम् इहापि यद् वादिना आशङ्क्यते वादी तो नास्ति। पूर्वपक्षेण महाप्रभु परमेश्वर केन हेतुना अस्मदादीनां साक्षात्कार सौकर्याय साहचर्यम् अनुमोदेत। तो अस्माकं साहचर्यं द्वयोः यत् साहचर्यं भवति जीवेशयोः तो केन हेतस्य हेतुः कः हेतुः निरतिशयवात्सल्यरूपेण सख्येन इति भावनाय सख्यप्रतिपादकस्य द्वासुपर्णेति मन्त्रस्य उपन्यासः। तो तत्र सख्यं तत्रैवं सख्यः सख्यानि जानते भद्रैषां लक्ष्मीर्णीतादिवाजे। अस्य मन्त्रार्थः यस्य वामीय सूक्ते मंत्र सक्तुमिव तितौ न पुनक्तौ पुनन्तो अत्र वर्तते। यत्र अत्र सखायः सख्यानि जानति सख्यवसा सख्यत्वं यत्र उभयोः नित्यसाहचर्यं भवति जीवेशयोः अत एव द्वास्विपर्णा इति मन्त्रस्य उपन्यासः। अत्र अस्माकं पक्षे तु सावधिकं भवति। यावत् स्वात्माभेदेन जीवस्य अभ्युपगमः जीवशिवः यावत् स्वात्माभेदेन परमशिवं नाभ्युगच्छति तावदेव जीवशिव परमशिवयोर्भेदः। एवं भेदे सति उभयोः सादृश्यात् उभयोः नित्यसौख्यम्। नित्यसख्यम् उभयोः नित्यसख्यम्। तो नियतिशय वात्सल्य रूपेण सख्येन इति विभावनाय सख्य प्रतिपादनस्य द्वासुपर्णा। सख्यः भवति समानख्यातिः समानख्यातिवताम् एव भवति सख्यम्। द्वासुपर्ण इति मन्त्रस्य उपन्यासः तथा भूते वात्सल्ये हेतु संसूचनाय तत्र एकः कर्ता भोक्ता संसारी सुखे दुःखी अन्यः निर्लिप्तः सदैव परमानंदे अनीशया शोचित मुह्यमानः जीवः नित्यस्वमहिमिनी जाल ईशते जालवान् ईशनीभिः तद्भवति ईश्वरः।
उभयोः नितान्तभेदे सति सख्यं कुतस्मादागतम्। वात्सल्ये हेतु संसूचनाय स्वविभूतिभूत इति विशेषणं। गोस्वामिनो गोष्वैव स्वकीयेषु वात्सल्यं युक्तम् इति भावः। अत्र यथा अ, वात्सल्यं गोस्वामिनः यथा गोषु वात्सल्यं भवति तथैव परमेश्वरस्य अपि स्वविस्फुलिङ्गभूतेभ्यः अंशांशि भावम् अधिकृत्य यद्वा किं नाम बिंब भावं पुरस्कृत्य सादृश्यकल्पनया सादृश्यं परिकल्प्य वात्सल्यं युक्तम् इति भावः। एतावता गुहां प्रविष्टौ आत्मानौ हि तद्दर्शना। तो ये बुद्धिजीवो परमेश्वरो वा इति भेदः एतावता मीमांसितं। बुद्धिजीवावेव तौ कुतः ऋतं पिबन्तौ इति भोक्तृत्वावगमात्। अस्मिन् ऋतं पिबन्तौ सुकृतस्य लोके अस्मिन् मन्त्रे भोक्तृत्वं श्रूयते। ऋतं पिबन्तौ तत्र पिबन्तौ इति द्विवचनं। बुद्धिजीवावेव कथम् अयश्रुति परमेश्वरस्य न भोक्तृत्वम् अनश्नन्यो विचाकशीति इति दर्शनात्। बुद्धिजीवयोः भोक्तृत्वं प्रसिद्धमेव। किंच जीवेश्वरयोः चेतनरूपयोः छायातपवद् अतीव वैलक्षण्यं नास्ति। यथा छायातपयोः अत्र अविनाभावः नास्ति किन्तु वैलक्षण्यं। बुद्धेः अचेतनत्वात् अस्ति जीवात् वैषम्यं तदेवं बुद्धिजीवौ। अत्र न्यायदर्शने भी बुद्धिः जड़ एव मन्यते न वा? सर्वमवाग अस्माकं सिद्धान्ते तु जडत्वात् परप्रकाश्यत्वात् बुद्धिः जड़ एव। न सन्ति। बुद्धेरचेतनत्वात् अस्ति जीवाद् वैषम्यं तदेवं बुद्धिजीवो इति प्राप्ते तदेवं बुद्धिजीवो इति पक्षः इति पूर्वपक्षः। सिद्धान्ते परमजीव परमेश्वरावेव गुहागतौ न तु बुद्धिजीवौ तयोरेव तं दुर्दर्शं गूढमनुप्रविष्टं गुहाहितं गौहरेक्षं पुराणम् इति गुहाप्रवेशदर्शनात् यदुक्तम् ईश्वरस्य न भोक्तृत्वम् इति तदपि न युज्यते। प्राणारामं मन आनन्दम् इति ब्रह्मणो अपि आत्मारामस्य मनोमात्र विषयस्वरूपानंद भोगदर्शनात् तथा पुराणं च आत्मशक्ति अमृतास्वाद प्रमोद रसिको इव अनंत परमानंद मकरंद मधुव्रतः। पुराणेऽपि ये प्रमोद रसिको युवा इति यावत् शिवः सदैव षोडश भगवान् दक्षिणामूर्तिः षोडशवार्षिकः आराध्यते। आत्मशक्ति अमृतास्वाद आत्मशक्तिजन्य अमृतस्य आस्वादन जन्य प्रमोदे रसिकः युवा भगवान् परमेश्वरः युवा भवति परमेश्वरः अनंत परमानंद मकरंद मधुव्रतः। अनंत परमानंदे अनंत इति संकुचितम् आनंदम् अर्थात् स्वात्मानंद लभीभूत ब्रह्माद्यानंद संतति इति कृत्वा स्वात्मान ब्रह्मादि मानुषम् आनंदम् आरभ्य और प्रजापति आनंद पर्यंतानां संकुचितानां सावधिकानां किंचित कत्व कदाचित कत्व और किंचित कत्व कदाचित कत्व सातिशयत्वादि दुष्टानाम् आनंदानाम् आनंदान् विहाय परमानंद अनंत परमानंद रूप मकरंदस्य मधुव्रतः यः परमेश्वरः भवति स तु तस्य परमेश्वरस्य भोक्तृत्वं भवति। परमेश्वरस्यापि भोक्तृत्वं भवति किन्तु ईदृशं भोक्तृत्वं भवति जीवस्य तु स्वकर्मफलभोक्तृत्वं प्रसिद्धम्। अत एव भोक्तृत्व तत्र भोक्तृत्व सामान्ये सति अपि उभयोः भोक्तृत्वे बहुभेदः। ऋतं पिबन्तौ सुकृतस्य लोके इति अनेन यद्यपि उभयोः भोक्तृत्व सामान्यं भोक्तृत्वं यावत्तु सामान्यं तत्र भोक्तृत्वं सामान्यं किन्तु भोक्तृत्व तत्र भोगेषु वैषम्यं वर्तते। तत्र किंचित् कर्तृत्व किंचित् ज्ञातत्वं किंचित् भोक्तृत्वादि संकुचित भोक्तृत्वं भवति जीवस्य
और अपरिमित अनंत परमानंद मकरन्दस्य भोक्तृत्वं भवति ईश्वरस्य एवं च तयोर्भोगस्य साधारणत्वेन श्रवणेऽपि तत्र विशेषः समाश्रियते भोक्तृविशेषा यथा राजभृत्यवत् राजभृत्यौ अन्नं भुञ्जाते राजापि अश्नाति राजभृत्यौ अन्नं भुञ्जाते इति वत् तत्तद् उचितान्न विशेषः तदुक्तं तयोर्न वैषम्यम् इति तन्न तयोः नित्यो नित्यानां तयोर्न वैषम्यं तयोः वैषम्यं नास्ति तन्न यतो नित्यो नित्यानां चेतनश्चेतनानाम् इत्यादि श्रुत्या नित्यत्व चेतनत्वादि जीवेश्वरयोः साम्येऽपि वैषम्यम् अनादिमण्डल सम्बन्ध भावाभावाभ्यां सम्भवति ज्ञाज्ञो द्वौ अजाौ ईशनानीशौ श्वेताश्वतरश्रुत्यां ज्ञः ईश्वरः परमेश्वरः अज्ञः जीवः द्वौ जीवः और ईशा अनीशः ईशः भवति ईश्वरः अनीशः भवति जीवः ज्ञत्वा ज्ञत्व स्वातन्त्र्यास्वातन्त्र्यादि धर्म वैषम्यम् अवगम्यते तो ये सिद्धांतितम ननु कथमेतयोः शरीर संबंधे समानेऽपि कस्यचित् अज्ञत्वादि अनर्थ संबंधः कस्यचित् अनर्थाभावः उभयोः तत्र स्वहस्तेन सार्धत्री किं हस्तबाहुपरिमितं शरीरं जीवस्य स्यात् यद्वा समस्त चिदचिद प्रपंच शरीरात्मकत्वं परमेश्वरस्य स्यात् शरीरित्व सामान्ये तत्र उभयोः भोक्तृत्वादि धर्मयोः वैषम्यम् उभयोः कथं स्यात् इति पूर्वपक्षेण आशंक्यते ननु कथमेतयोः शरीरसम्बन्धे समानेऽपि कश्चित् अज्ञत्वादि अनर्थसम्बन्धः कस्यचित् अनर्थाभावः न सुख दुःखयोर्नैकाश्रयत्वं प्रयोजनं किन्तु स्वातन्त्र्यास्वातन्त्र्यमेव तो सुख दुःखयोः एकाश्रयत्वं प्रयोजकं नास्ति एकस्मिन्नेव वृक्षे एकस्मिन्नेव शाखायां जीवेश रूपिणौ पक्षिणौ स्थितौ तत्र एकस्मिन्नेव तत्र एकस्य तत्र स्वातंत्र्य तत् एकाश्रयत्व प्रयोजकं सुख दुःखयोः नास्ति किन्तु स्वातंत्र्य अस्वातंत्र्यम् एव ईश्वरः भवति नित्य स्वतंत्र शक्तिधामः ईश्वरः भवति नित्य और जीवः जीवे स्वातंत्र्यं न भवति तथा हि श्रुति ये सामुपञ्चाशायाम् एकः श्लोकः वर्तते किन्तु ज्ञस्त्वं किन्तु किन्तु ज्ञस्त्वं सकल अहम प्रकृत्यैव चाज्ञः अहम प्रकृत्यैव चाज्ञः तत्र स्वातन्त्र्यं परमेश्वरस्य अस्वातन्त्र्यं जीवस्य एव सुख दुःखयोः हेतुः समाने वीक्षे पुरुषो निमग्नो अनीशया शोचति मुह्यमानं जुष्टं यदा पश्यन्त्यन्यमीशम् अस्य महिमानम् इति वेत शोकः स एव यदानीम् ईश्वरं स्वात्मा भेदेन अभ्युपगच्छति तदानीं तस्य शोकः अर्थात् द्वैत प्रसक्त शोकमोहादि परंपरा नश्यति अस्य अग्रे स्वविचारेषु तो अथ इदानीं स्वप्नदृष्टस्य असदुक्तिसंभावनां निरसयन्
कल्पनायाश्चापि मृषात्वम् अपनुदन् गाढोपन्तर्जापो शांत विषयो पप्लव दृष्टान्तमुखेन विनेयजन अभिमुखीकाराय शक्तिं विशिनष्टि। अत्र स्मृतो स्वप्न संप्रथन कल्पयोश्च यत् स्मृतौ स्फुरति वस्तुबिंबितं स्वप्न संप्रथन कल्प बिंबवर्जम प्रतिबिंबः प्रतिबिंबम प्रतिबिंबम न भवति प्रतिबिंबः न भवति बिंबवर्जम अतएव तस्य उदाहरणं दीयते। बिंब प्रति भगवत्याः अचिन्त्य सामर्थ्यात् बिंबं बिंबरहितम् अपि प्रतिबिंबः शक्यते। यद्वाक् तत्कथं भवति बिंब प्रतिबिंबयो उभयोः आधारभूता भवति। अतएव स्वप्न संप्रथन कल्पयोश्च स्वप्न और कल्पनायां तत्र स्वयं यद् प्रतिबिंबः भवति असद्वस्तोः बिंबे असति अपि तस्य भवति प्रतिबिंबः। शक्त्याभावेऽपि देवेशी भवेदानंद संप्लवः इति विज्ञान भैरवे शक्त्याभावेऽपि देवेशी भवेदानंद संप्लवः अस्मिन् धारणायां बिंब अर्थात बिंबभूते शक्तेरभावे भी यत् आनंद संप्लवः भवति तदानंद संप्लवः तत्र भवति प्रतिबिंब स्थानीयो। यतो हि बिंबाभावे भी तस्य आनंदस्य संप्लवः भवति अतएव आनंद संप्लवः भवति। अतएव अत्र पक्षः अत्र पूर्वपक्षः भवति स्वप्नस्य असदुक्तिः स्वप्नं भवति यत् वस्तुतः स्वप्रतीति समकाले सत्तया प्रतिभासमानत्वं किन्तु तस्य यदानीं तस्य व्यतिरेकिन सुषुप्ति अवस्थायां जागृत अवस्थायां यदानीं तत्र स्वप्नावस्थायां स्वप्नाभिमानिनः शरीरस्य और स्वप्नावस्थायां यत् प्रतीयते स्वप्नावस्थाया अभिमानी स्वप्नावस्थायाः शरीरस्य यदानीं व्युत्थाने सति यद्वा तस्य अनन्तर सुषुप्त्यवस्थायाः सति तस्य सत्ता न भवति अतएव तत्सर्वम् असदिति उच्यते। अन्यथा ग्रहणम् अन्यथा गृह्णतः स्वप्नं निद्रातत्त्वमजानतः स्वप्नं निद्रातत्त्वमजानतः विपर्यासे तयोक्षीणे तुरीयं पदमश्नुते। स्वप्नदृष्टस्य असदुक्तिसंभावनां निरस्य और कल्पनायाः चापि मृषात्वम् अपनुदन् तत् गारुड मंत्र जापोपशांत विषयोपप्लव दृष्टान्तमुखेन विनेयजनमनुविकार शक्तिं विषय। अत्र विनेयजन आगमिके सर्वत्र गुरुपरंपरा एव प्रशस्ता। गुरुपारंपर्य विखुराः मंत्रापि ते नश्यन्ते शरदभ्रवत्। गुरुपारंपर्येण एव सर्वं ज्ञायते। गुरुपरंपरायां ये स्थापिताः तेषां कृते अत्र किमपि नास्ति शङ्कावसरः। तत्र सन्देहास्पदं किमपि न भवति आगमिकेषु। स्वप्नदृष्टमसदित्यसद्वचो स्वप्नदृष्टमसदित्यमसद्वचो दिव्य एष यदिह प्रमाणितः दिव्य एष यदिह प्रमाणितः कल्पनापि न मृषा फलं शिवे कल्पनापि न मृषा फलं शिवे यत्सितं गरुडभावनादिजम् यत्सितं गरुडभावनादिजम्। इदानीं गारुडीः विष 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 प्रमुख विष विष विषादि अपाकरण प्रयोगं करोति तदानीं स तु स्वयं अहं गरुड एव इति भावयति। अहम् एव गरुडः इति भावयन् सम्मन्त्रादि प्रयोगेण विषम् अपाकरोति। तो यथा गरुड भावनादिजं यत् कल्पना यत् मृषाफलं भवति गरुड अत्र एवं मोहनीयं कि आगमे ये किं सन्ति किं नामधेय शिवं मणिजी शिवं त्रिपाठी जी जी स्वामी। आगमे असद्भावः न भवति कस्यात् जी आगमे भवति कः सद्भाव विशेषः गगन कुसुमात् भवति। कुसुमस्य गगन कुसुमः कुसुमवत् एव सद्भूतः
सत् ख्याति यदि वक्तव्यम ख्यातिरेवावशिष्यते। ख्यातिरित्येव यदि वक्तव्यम ख्यातिरेवावशिष्यते। ख्याति ही अपि ख्यातिरपि ख्यातिरेव ख्यातिरपि ख्यातिरेव। तो एवं कल्पनापि न मृषाफलं शिवे, हे भगवती कल्पनापि मृषाफलं न भवति। मृषाफलं स्यात् चेत् यत् शिवाय अस्माभिः समर्प्यते शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं तत् मनसा यत् समर्प्यते एकसहस्रपरिमितं ये शाकादिकं, तो तत् मृषा न भवति। शिवः तं सत्यवद् गृह्णाति। आगमिकानां सिद्धान्ते भवति ये मृषा ये जीवस्य यत् मृषा कल्पना भवति तस्यापि आधारः शिव एव सद्भूतं भवति। नो चेत् तस्य प्रतीतिः न स्यात्। अत एव कल्पनापि मृषा कृत्रिमापि शिवे भक्तिः अकृत्रिमफलप्रदा। सा अकृत्रिमा चेत् किं फला इति स्वयं वद। स्वप्न दृष्टम असद इत्यसदवचो दिव्य एष यदिह प्रमाणितः। तो तत्र असत् स्वप्नेपि प्रतिबिंबक दर्शनादि कार्याणि असदिति कश्चन प्रामादिकं मन्तव्यम्। स्वप्ने यदि प्रतिबिंब स्वप्ने तत्र स्वप्न एक देवी भवति स्वप्नवराहि। स्वप्ने शुभाशुभं किं वर्तते भवतः केनचित् उपास्यते। स्वप्ने शुभाशुभयोः दुःस्वप्नहारिणीं वन्दे वाराहीं। स्वप्ननायिका वाराही वर्तते। तो स्वप्ननायिकया यत् स्वप्ने निर्दिश्यते तत्सर्वं सत्यं भवति। स्वप्ने शुभाशुभयोः संसन्तीं स्वप्ने शुभाशुभयोः स्वप्नवाराही इति काचित् देवी भवति। सा देवी सा एव देवी कल्पनापि न मृषाफलं शिवे। तया स्वप्ने यत् उपदिश्यते तद्मृथा न भवति। तत्र स्वप्न सामान्यात् स्वप्न दृष्टम असत् इति असद्वचो दिव्य एष यदि प्रमाणितः। स्वप्ने यत् असद् सद्वचम यद् असत् असद् इति कथनं तस्य अकथनं प्रामादिकं मन्तव्यम्। स्वप्ने यथा केषाञ्चित् स्वप्ने भवति स्वप्ने ते एकः प्रयोगः वर्तते अस्मिन् भगवद्गीतायां शिष्यस्तेऽहं शाधिमां तां प्रपन्नम् अस्य पूर्वं किं वर्तते। पृच्छामि त्वां धर्मसम्मूढचेता शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम्। अस्य मन्त्रस्य अनुष्ठानं विधाय स्वप्नात् पूर्वं किञ्चित् कालं जप्त्वा यदि शयनं कुर्यात् तो स्वप्ने तस्य यत् भगवतः आदेशः प्राप्यते। स्वप्ने शुभाशुभयोर्शंसन्तीं भक्तकार्ययोः दुःस्वप्नहारिणीं वन्दे वाराहीं स्वप्ननायिकां। स्वप्ननायिका स्वप्ने शुभम अशुभम वा ज्ञापयति। एवं शिवः भगवान् कृष्णः तत्र इदानीं स्वप्ने एनं मन्त्रं जप्त्वा यदि शयनं कुर्वीत स्वप्ने तस्य समाधानं भगवान् स्वयं पृच्छ। तो स्वप्नदृष्टम् असद् इति असद्वचो दिव्य एष यदिह प्रमाणितः। तो कः तत्र अस्य अप्रामाणिकम् अस्य प्रामाणिकत्वं प्रामादिकं मन्तव्यं। दिव्य एष यदिह प्रमाणिकः। यदि दिव्यं स्वप्नं स्वप्ने कश्चित् केचन उपदिशन्ति महार्दं मञ्जरी कयाचित् देव्याः दूती देव्याः त्रिशूल कंधा शूल कपालधारिणी देव्याः अस्य महेश्वरानन्दनाथाय सप्तति गाथा देव्याः स्वप्ने निर्दिष्टा। स्वप्ने या निर्दिष्टाः सा सत्य एव सन्ति। सत्यवत् भवन्ति। कल्पनापि न मृषाफलं शिवे। एवं कल्पनापि
मृषाफलं न भवति। गारुडी विषादीन् अपाकुर्वन् स्वयं स्वात्मानं गरुडवत् भावयति कल्पयति। अहं गरुडः इति स्वात्मानं कल्पयति। देवीं वा गरुडरूपेण कल्पयति। ससर्पाणां दर्भं शमयति शकुन्ताधिपैव ज्वरपृष्ठां दृष्ट्या सुखयति सुधाधारशिरया। तो तन्मिथा न मृषा न भवति। स तु मृषा एव स्वयं स्वात्मा आत्मानं गरुडवत् भावयति, किन्तु तस्य विषापाकरणं शक्यं भवति। अत एव मैवं वक्तव्यं यत् प्रतिबिंबं बिना प्रतिबिंबः न भवति। और बिंबस्य कृते यदि स्वप्न और कल्पना इत्यस्य दृष्टान्ते भवता दृष्टान्तेन एवं आशंक्यते यत् बिंबं बिना यत् स्वप्ने कल्पनायां यत् प्रतिबिंबं विनापि यत् बिंबं विनापि यत् प्रतिबिंब्यते तत्सर्वं मृषा भवति। तन्न तस्य कृते गारुडी इत्यस्य संकल्प विषये गारुडिनः दृष्टान्तं दीयते और दिव्य मंत्रादीनां भवति स्वप्न विषये दृष्टान्तः। ते यद्यपि स्वप्नावस्थायां प्राप्ताः अनुभूताः तथापि ते मिथ्या न भवन्ति। वत्र सप्तति गाथानाम् और अन्यत्रापि बहुभिः स्वप्ने शुभाशुभयो तत् स्वप्नवाराही मंत्रस्य स्वप्नमाणवक मंत्राणां प्रयोगेण स्वप्ने इष्ट तत्र स्वप्ने शुभाशुभयोः ज्ञानं भवति। यदि स्वप्ने यत्किमपि भवति तत्सर्वं मिथ्या एव स्यात् तो तत् एवं न भवितुमर्हति। अतएव वादिना यत् स्वप्नकल्पना इत्यनेन बिम्बं विना प्रतिबिम्बस्य संभवः इति आशंकितं तत्र यत् दृष्टान्तद्वयं दत्तं तयोः अनेन समाधानं जातम्। ओम नमोऽहं पदार्थाय कानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदात्म परमार्थावभातिने नम्यन्ते स्वामी चरणा